श्रीपञ्चवदनायाञ्जनेयाय नमः। अस्य श्री पञ्चमुखहनुमन्मन्त्रस्य ब्रह्मा ऋषि गायत्री छन्दः। पञ्चमुख विराट हनुमान देवता हिरण्यबीजम्। श्री शक्ति क्रां कीलकम् क्रूकवचम् क्रैं अस्त्राय पट् इति दिग्बन्धः। श्री गरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि। यत्कृतं देवदेवेन दानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रतुण्डमहाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम्। पूर्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेदत्तारकख्यं महासुरम्। जघान शरणं तत्स्यात् सर्वशत्रुहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्तमम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम्। भिन्दिपालं ज्ञानमुद्रां दशभिभुनिपुङ्गम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दीयमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देहं हनुमद्विस्मतो मुखम् पञ्चास्यं च्युतमनेकविचित्रवर्णनत्रम्। शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरुपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशो मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परम्। शत्रुसंहर मां रक्ष श्रीमन्नापदम् उत्थर। ॐ हरिमर्कट मर्कट मन्त्रमिदं परिलिख्य
प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन दानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डमहाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेण तारकख्यं महासुरम् जघान शरणं तत्स्यात् सर्वशत्रुहरं परम् ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्तमम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम् भिन्दिपालं ज्ञानमुद्रां दशभिवुनिपुङ्गम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दीयमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देहं हनुमद्विस्मतो मुखम् पञ्चास्यं च्युतमनेकदिचित्रवर्णनत्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशो मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापदमुत्थर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता हरिमर्कटाय स्वाहा ॐ नमो भगवते पञ्चदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरहो गगनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरुडाननाय सकललिशिहराय स्वाहा ॐ नमो भगवते पञ्चदनायोत्तरमुखाय
ऋषि है अनुष्टुप छंद है पंचमुख वीर हनुमान देवता। हनुमानिति बीजं वायुपुत्र इति शक्ति अंजनीसुत इति कीलकम्। श्रीरामदूत हनुमत् प्रसाद सिद्धर्थे जपे विनियोगः इति ऋष्यादिकं विन्नसे। ॐ मञ्जमे सुतारणमुष्टाकर्णोदित अग्रमोदये परचर्यां नमः। ॐ गायुपुष्पाय मन्नमाद्यां वमः। ॐ अन्तिमौमाय कवानिताद्यां नमः। ॐ नावनूपाय कनिश्रिताद्यां वमः। ॐ पञ्चमुख हनुमते तृणतनपरपृष्ठाभ्राम्। ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि। यत्कृतं देवदेवेन दानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम्। दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजो वपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रतुण्डमहाबलम्। सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम्। पातालसिंहवेतालज्वररोगादिकृन्तनम्। पूर्वं हयाननं घोरं दानवान्तकरं परम्। येन वक्त्रेण विप्रेण तारकख्यं महासुरम्। जघान शरणं तत्स्यात् सर्वशत्रुहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्तमम्। मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम्। भिन्दिपालं ज्ञानमुद्रां दशभिभुनिपुङ्गम्। एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणभूषितम्। दीयमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देहं हनुमद्विस्मतो मुखम्। पञ्चास्यं च्युतमनेकदिचित्रवर्णनत्रम्। शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं। पिङ्गाक्षमाद्यमनिशो मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परम्। शत्रुसंहर मां रक्ष श्रीमन्नापदमुत्थर। ॐ हरिम
ऋषि है अनुष्टुप छंद है पंचमुख वीर हनुमान देवता। हनुमानिति बीजं वायुपुत्र इति शक्ति अंजनीसुत इति कीलकम्। श्रीरामदूत हनुमत् प्रसाद सिद्धर्थे जपे विनियोगः इति ऋष्यादिकं विन्नसे। ॐ मञ्जमे सुतारणपुष्टकढुं क्रमोदये परचर्यां नमः। ॐ गायुपुष्पाय मट्नमाद्यां वमः। ॐ अन्तिमौमाय कमानिताद्यां नमः। ॐ नावनूपाय कनिश्रिताद्यां वमः। ॐ पञ्चमुख हनुमते कृणतनपरपृष्ठभ्रातम्। शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन दानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम्। दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रतुण्डमहाबलम्। सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम्। पूर्वं हयाननं घोरं दानवान्तकरं परम्। येन वक्त्रेण विप्रेण तारकख्यं महासुरम्। जघान शरणं तत्स्यात् सर्वशत्रुहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्तमम्। मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम्। भिन्दिपालं ज्ञानमुद्रां दशभिभुनिपुङ्गम्। एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणभूषितम्। दीयमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देहं हनुमद्विस्मतो मुखम्। पञ्चास्यं च्युतमनेकदिचित्रवर्णनत्रम्। शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं। पिङ्गाक्षमाद्यमनिशो मनसा स्मरामि। मर्कटेशं महोत्साहं सर्वशत्रुहरं परम्। शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटमर्कटमन्त्रमिदं
मुञ्चति वामलता ॐ हरिमर्कटाय स्वाहा ॐ नमो भगवते पञ्चदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरहो गगनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरुडाननाय सकललिशिहराय स्वाहा ॐ नमो भगवते पञ्चदनायोत्तरमुखायादिवराहाय सकलसम्पत्कराय स्वाहा ॐ नमो भगवते पञ्चदनायोपमुखाय हयग्रीवाय सकलजननशङ्कराय स्वाहा ॐ श्रीपञ्चमुख हनुमन्मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः पञ्चमुखवीर हनुमान् देवता हनुमानिति बीजं वायुपुत्र इति शक्तिः अञ्जनीसुत इति कीलकम् श्रीरामदूत हनुमत्प्रसाद सिद्धर्थे जपे विनियोगः इति ऋष्यादिकं विन्नसे ॐ मञ्जमे सुतारणमुष्टाकरुणमोहित ॐ क्रमोदये पर्जन्यजां नमः ॐ गायुपुष्पाय मन्नमाद्यां वमः ॐ अन्तिमौमाय कवारिताद्यां नमः ॐ नावनूपाय कनिश्रिताद्यां वमः ॐ पञ्चमुख हनुमते तृणतनपरपुष्पं ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन दानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डमहाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेण तारकख्यं महासुरम् जघान शरणं तत्स्यात् सर्वशत्रुहरं परम् ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशमं कुशपर्तमम्
दशभिवुनिपुङ्गम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दीयमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देहं हनुमद्विस्मतो मुखम् पञ्चास्यं च्युतमनेकदिचित्रवर्णनत्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशो मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापदमुत्थर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता हरिमर्कटाय स्वाहा ॐ नमो भगवते पञ्चददनाय पूर्वगपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदननाय पश्चिममुखाय गरहो गगनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदननाय पश्चिममुखाय गरुडाननाय सकललिशिहराय स्वाहा ॐ नमो भगवते पञ्चदननायोत्तरमुखायादिवराहाय सकलसम्पत्कराय स्वाहा ॐ नमो भगवते पञ्चदननायोपमुखाय हयग्रीवाय सकलजननशङ्कराय स्वाहा ॐ श्रीपञ्चमुख हनुमन्मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः पञ्चमुखवीर हनुमान् देवता हनुमानिति बीजं वायुपुत्र इति शक्ति अञ्जनीसुत इति कीलकम् श्रीरामदूत हनुमत्प्रसाद सिद्धर्थे जपे विनियोगः इति ऋष्यादिकं विन्नसे ॐ मञ्जमे सुतारणमुष्टाकर्णोदित ॐ क्रमोदये पर्जन्यज्ञां नमः ॐ गायुपुष्पाय मन्नमाज्ञां वमः ॐ अन्तिमौहाय भवानिताज्ञां नमः ॐ नामरूपाय घनश्रिताज्ञां वमः ॐ पञ्चमुख हनुमते गुणगणपरपुष्कं ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन दानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्रा
तस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डमहाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेदत्तारकख्यं महासुरम् जघान शरणं तत्स्यात् सर्वशत्रुहरं परम् ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्तमम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम् भिन्दिपालं ज्ञानमुद्रां दशभिभुनिपुङ्गम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितम् दीयमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देहं हनुमद्विस्मतो मुखम् पञ्चास्यं च्युतमनेकदिचित्रवर्णनत्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशो मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापदमुत्थर ॐ हरिमर्कटमर्कटमन्त्रमिदम् परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिमर्कटाय स्वाहा ॐ नमो भगवते पञ्चददनाय पूर्वगपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदननाय पश्चिममुखाय गरहो गगनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदननाय पश्चिममुखाय गरुडाननाय सकललिशिहराय स्वाहा ॐ नमो भगवते पञ्चदननायोत्तरमुखायादिवराहाय सकलसम्पत्कराय स्वाहा ॐ नमो भगवते पञ्चदननायोपमुखाय हग्रीवाय सकलजननशङ्कराय स्वाहा ॐ श्रीपञ्चमुख हनुमन्मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः पञ्चमुखवीर हनुमान् देवता हनुमानिति बीजं वायुपुत्र इति शक्ति अञ्जनी
वक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन दानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डमहाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेत तारकख्यं महासुरम् जघान शरणं तत्स्यात् सर्वशत्रुहरं परम् ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्टमम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम् भिन्दिपालं ज्ञानमुद्रां दशभिवुनिपुङ्गम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितम् दीयमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देहं हनुमद्विस्मतो मुखम् पञ्चास्यं च्युतमनेकदिचित्रवर्णनत्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशो मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदम् परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिमर्कटाय स्वाहा ॐ
प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन दानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डमहाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेण तारकख्यं महासुरम् जघान शरणं तत्स्यात् सर्वशत्रुहरं परम् ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्तमम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम् भिन्दिपालं ज्ञानमुद्रां दशभिभुनिपुङ्गम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितम् दीयमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देहं हनुमद्विस्मतो मुखम् पञ्चास्यं च्युतमनेकदिचित्रवर्णनत्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशो मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापदमुद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिमर्कटाय स्वाहा ॐ नमो भगवते पञ्चददनाय पूर्वगपिमुखाय सकलशत्रुसंहारकाय स्वाहा
वक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन दानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डमहाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेण तारकख्यं महासुरम् जघान शरणं तत्स्यात् सर्वशत्रुहरं परम् ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्दमम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम् भिन्दिपालं ज्ञानमुद्रां दशभिभुनिपुङ्गम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितम् दीयमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देहं हनुमद्विस्मतो मुखम् पञ्चास्यं च्युतमनेकदिचित्रवर्णनत्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशो मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापदमुत्थर ॐ हरिमर्कटमर्कटमन्त्रमिदम् परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता ॐ हरिमर्कटाय स्वाहा ॐ नमो भगवते पञ्चदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरहो गगनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चदनाय पश्चिममुखाय गरुडाननाय सकललिशिहराय स्वाहा ॐ नमो भगवते पञ्चदनायोत्तरमुखाय
ऋषि है